Hari Om Hari Om. चांदी टाइम दिया। ओके हरिओम। अथ श्री शाम्ब सदाशिवेभ्यो ध्याये ध्यानं। हरिः ओम। गणानां त्वा गणपतिगुं हवामहे, प्रियाणां त्वा प्रियपतिगुं हवामहे, निधीनां त्वा निधिपतिगुं हवामहे। वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधं मा अम्बे अम्बिके अम्बालिके नमानयति कशना सशतस्वगः सुभद्रिकां काम्पीलवाशनिं मा। श्री गणपतिर्देवीभ्यो नमो नमः। गौरी देवीभ्यो नमो नमः। ध्यायी ध्यानान् समर्पयामि। छोड़ेंगे पात्र पे, शिव जी के सामने छोड़ देंगे। पुनः रखेंगे, पुनः अक्षत पुष्प, अक्षत पुष्प रख करके शिव जी के गणों का ध्यान लगाना है आपको, है ना। हरिः ओम। आयिगुं वृष्णीकमीतरं सदन्मातरं पुरः पितरं च प्रशस्तवः। हरिः ओम। भद्रं कर्णेभिः शृणुयाम देवा, भद्रं पश्येमाक्षभिर्यजत्राः, स्थिरैरङ्गैस्तुष्टुवागुंस्तनूभिर्वसेमहि देव्यहितं यदायुः। ॐ यं क्रन्दं प्रथमं जायमाना उद्यत्स मुखात् वा पूरिखाता सेनस्य पक्षा हरिणस्य बाहु उपस्त्य जाते अर्यवर्णं मा। हरिः ओम। मा वयगुं सोमव्रतेन तव मध्व प्रप्राण प्रजावशोः। हरिः ओम। मा असवे स्वाहा, वसवे स्वाहा, विभुवे स्वाहा, विवस्तवे स्वाहा, गणश्रिये स्वाहा, गणपतये स्वाहा, विभुवे स्वाहाधिपतये स्वाहा, सूसाय स्वाहा, सं सर्पाय स्वाहा, चंद्रमाय स्वाहा, ज्योतिके स्वाहा, मलिमुचाय स्वाहा, दिवापतये स्वाहा। नमोस्तु सर्पेभ्यो ये के च पृथिवी मनुः, ये अंतरिक्षेभ्यो, ये दिवेभ्यो सर्पेभ्यो नमो नमः। श्री शिवगणेभ्यो नमो नमः। ध्याये ध्यानां समर्पयामि। समर्पित करेंगे। पुनः अक्षत रख लेंगे, हाथों पे बिल्वपत्र रख लेंगे और हाथ जोड़ करके श्री शाम्ब सदाशिव नर्मदेश्वर महादेव शंकर भगवान का ध्यान लगाएंगे हाथ जोड़ करके। ॐ ध्यायेत नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवराभीतिहस्तं प्रसन्नं पद्मासेनं समन्तात् स्तुतिं मम गणैर्व्याघ्रकृत्तिं वशानां विश्वाद्यं विश्ववन्द्यं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं। श्रीनर्मदेश्वराय शाम्ब सदाशिवेभ्यो नमो नमः। ध्यायामि समर्पयामि। बोले शंकर भगवान की जय। समर्पित करेंगे। पुनः हाथों पे बेलपत्र रख लेंगे, अक्षत रख लेंगे, है ना। बेलपत्र अक्षत रख करके भगवान नर्मदेश्वर महादेव को आसन प्रदान करना है ना, कि प्रभु आप आकर के आसन ग्रहण करेंगे, ऐसा भगवान से निवेदन करते हुए बेलपत्र अक्षत जो है आसन के निमित्तार्थ समर्पित करना है आपको। हरिः ओम। याते रुद्रशिवा तनूरघोरा पापकाशिनी तया न सन्तमया गिरिचन्ताभिशाकसीः रम्यं सुशोभितं दिव्यं सर्वसौभाग्यकार शुभम् आसनं च मया दत्तं गृहाणां परमेश्वरा भगवते शाम्ब सदाशिवेभ्यो नर्मदेश्वराय महादेवेभ्यो नमो नमः। आसन निमित्तार्थे बिलपत्राणिम् अक्षतं समर्पयामि। समर्पित कर देंगे। जल से स्नान समर्पित करना है भगवान को। पाद्य अर्घ आचमन आसन निमित्तार्थ 4 बार जल समर्पित कर देंगे। हरि ओम। यामि खुंगिरशन्तहस्ते बिभर्खस्तवे शिवां गिरिततां कुरु माहि गुंसेः पुरुखं जगत शिवेन वचसा त्वा गिरिसाच्छा बदामसि जथा न सर्वमि जगदगुंशुमना असत अध्यवचा तदिभक्तः प्रथमो देव्योऽभिकक अहिंस सर्वांस धान्यो धराचि परा स्वाहा। भगवते शाम्ब सदाशिवेभ्यो नर्मदेश्वराय महादेवेभ्यो नमो नमः। पाद्योपाद्यं हस्तो अर्घ्यम आचमन्यम स्नानिकेन जलं समर्पयामि। शुद्धोदकेन स्नानं, शुद्ध जल से स्नान समर्पित करेंगे भगवान पे। शुद्धवालः सर्वशुद्धवालो मणिवालस्तयाश्विनः श्वेताः श्वेताक्षोरुणर्चे रुद्राय पशुपतये कारणाश्यामा अवलिप्तान् रौद्रानभो रूपा पार्जन्याः। भगवते शाम्ब सदाशिवेभ्यो नर्मदेश्वराय महादेवेभ्यो नमो नमः। शुद्धोदकेन स्नानीयं जलं समर्पयामि। शुद्धोदक जल स्नाने आन्ते पयः स्नानं, दूध से स्नान समर्पित करेंगे। मन में शाम्ब सदाशिव। ॐ पयः पृथिव्यां पय ओषधीको पयो दिव्यन्तरिक्षे पयोधाः पयस्पतिः प्रतिसः सन्तु मह्यं। पय स्नानान् समर्पयामि। पूरा डाल दीजिए दूध जो रखें। श्री भगवते शाम सदाशिवेभ्यो नमो नमः। पय स्नानान् समर्पयामि। पय स्नानयान्ते शुद्धोदकेन जल स्नानं, शुद्ध जल से स्नान समर्पित करेंगे। शुद्धोदकेन स्नानीयं समर्पयामि। आचमन्निकेन जलं समर्पयामि। आचमन्निकेन जल उपरांतेन दधि स्नानम, जल से एक बार आचमन छोड़ देंगे। जो भी होगा ना उससे जल छिड़काव कर दीजिए। हाँ, पुष्प से छिड़काव कर देंगे। चलिए अब दही से स्नान करवाएंगे भगवान का। ॐ दधिग्राभ्रो अकारिकं जिष्णोरसवाजिनः सूर्वीनो मुखाकरत्प्रण आयुगुंहितारिकत। भगवते शाम सदाशिवेभ्यो नमो नमः। दधि स्नानान् समर्पयामि। दधि स्नानयान्तेः शुद्धोदकेन स्नानां, दधि के उपरांत जो है शुद्ध जल से स्नान समर्पित करेंगे भगवान पे। लोटे से उठा, हल्का सा थोड़ा सा छोड़। भगवते शाम सदाशिवेभ्यो नमो नमः। दधि स्नानान्ते शुद्धोदकेन जले स्नानं समर्पयामि। आचमन्निकेन जलं समर्पयामि। घी से स्नान समर्पित करेंगे। ॐ घृतमिमिक्षे घृतमस्य योनिर्घृते श्रितो घृतमस्य धाम अनुस्वधमा माधयस स्वाहा कृतं वृषभवक्षि हव्यम्। भगवते शाम सदाशिवेभ्यो नर्मदेश्वराय महादेवेभ्यो नमो नमः। घृतेन स्नानां समर्पयामि। घृतेन स्नानयान्ते शुद्धोदकेन जले स्नानां समर्पयामि। शुद्धोदक जल स्नानयान्ते आचमन्निकेन जलं समर्पयामि। आचमन्निकेन जल उपरान्तेन मधु उठा लें। रथ से स्नान करवाएंगे। ॐ मधुवातारितायते मधुक्षरन्ति सिन्धवः माध्वीर्णः सन्तोषधि मधुनक्तोषसो मधुमतवार्थिवगुं रजः मधुद्यौरस्तु नः पिता मधुमाननो वनस्पतिर्मधुमाम् अस्तु सूर्यः माध्वीर्गावो भवन्तु नः। मधुस्नानां समर्पयामि। भगवते शाम सदाशिवेभ्यो नर्मदेश्वराय महादेवेभ्यो नमो नमः। मधुस्नानयान्ते शुद्धोदकेन जले स्नानं, शुद्धोदक जल स्नानं समर्पयामि। शुद्धोदक जल स्नानयान्ते शर्करा स्नानं, शक्कर से स्नान समर्पित करेंगे। ॐ तान् शर्करा अभवञ्च शर्कराणां शर्करा तं वज्रोणै शर्करा पशुरग्नीय शर्करा मेरग्नि परिवृणोति वज्रोणैवाशं परिदयातिः। श्रीशां सदाशिवेभ्यो नमो नमः। श्री नर्मदेश्वराय महादेवेभ्यो नमो नमः। शर्करा स्नानां समर्पयामि। शर्करा स्नानयान्ते शुद्धोदकेन जले स्नानं, शुद्धोदक जल स्नानयान्तेन पंचामृत ले लेंगे और पंचामृत से स्नान समर्पित करेंगे। ॐ पंचनद्याः स्तोत्रशः सरस्वती तु पञ्चदासो देशे भवत्सरितः। श्रीशां सदाशिवेभ्यो नमो नमः। पंचामृतेन स्नानां समर्पयामि। पंचामृतेन स्नानयान्ते शुद्धोदकेन जले स्नानं, शुद्ध जल से स्नान करवाएंगे भगवान का। शुद्धवालः सर्वशुद्धवालो मणिवालस्ते अश्विनः श्वेताः श्वेताक्षोरुणर्जे रुद्राय पशुपतये कारणाश्याम अवलिप्तान रौद्रान। नौस्तवामिन्द्रसवां बृहस्पतिः। प्रादर्शा नित्यपुष्टाङ्करेषणेमीश्वरेण सर्वभूतानां तामिहोपहवये श्रियं। भगवते शां सदाशिवेभ्यो नमो नमः। गन्धोदकेन स्नानां समर्पयामि। गन्धोदकेन स्नानयान्ते। नमः शम्भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। जयते हनः उशतेरिव मातरः तस्मा अरङ्गममामवो यक्षक्षयाय जिन्वथ आपो जनयथा च नः। जल क्यों है ना? गंगा जल से स्नान करवा देंगे। पुष्प मिश्रित जल होगा, गुलाब जल, केवड़े का जल से स्नान समर्पित करवाएंगे भगवान पे। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं मा उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात्। भगवते शां सदाशिवेभ्यो नमो नमः। पुष्पेन जले स्नानं समर्पयामि। पुष्पेन जल स्नानयान्ते गङ्गाजलेन स्नानं मा। एतर्थानि व्रजरन्दिताहस्तानि खङ्गिणः ते कागुंसहस्रयोजनेव धन्वानि तन्मषे। सर्वोपचारार्थे स्नानीयं जलं समर्पयामि। जल डाल करके भगवान को अच्छे से स्नान साफ करवा देंगे। साफ से स्नान करवा करके वस्त्र वस्त्र इत्यादि समर्पित करेंगे। फिर चलिए वस्त्र छोड़ेंगे। असौजो सर्वदिनीलगृभ्यो विलोहितः उतैनं गोपा अदृशन्नजिष्णन् मृटयार्तिनः। श्रीशां सदाशिवेभ्यो नमो नमः। वस्त्रेण समर्पयामि। वस्त्रान्ते यज्ञोपवीतं मा यज्ञोपवीतं परमं पवित्रं प्रजापतिर्य सहजं पुरस्तात् आयुष्यमुग्रां प्रतिमुञ्च शुभ्रां यज्ञोपवीतं बलमस्तु तेज। भगवते नर्मदेश्वराय शां सदाशिवेभ्यो नमो नमः। वस्त्रं समर्पयामि। आचमन्यं जलं समर्पयामि। यज्ञोपवीतं समर्पयामि। आचमन्यकेन जलं समर्पयामि। कुंड तिलक लगवा देंगे और एक बेलपत्र छुड़वा करके, अक्षत छुड़वा करके अभिषेक फिर प्रारंभ करेंगे। सफेद चावल थोड़ा छोड़ दीजिए। बेलपत्र एक चढ़ा देंगे, फिर एक जो है प्रारंभ करेंगे। ओम क्षन्नमीमदन्ताहवप्रियाय धूखता हस्तग्नोखनष्टा नविष्ठयामति योजान्विन्द्रते हरिः। भगवते शां सदाशिवेभ्यो नमो नमः। अक्षतं समर्पयामि। नमो बिल्बिने च कवचिने च नमो पर्मिणे च वर्धने च नमः श्रुताय च श्रुत्सेनाय च नमो दुन्दुभ्याय च हनन्याय च बिलपत्राणिं समर्पयामि। चलिए न्यास है ना बाबूजी, न्यास करेंगे आप भैया। जहाँ जहाँ स्पर्श करते जाएंगे अपने अंगों को देख करके आप भी करते रहेंगे। हरि ओम मनो ज्योतिर्जुखतामाजस बृहस्पतिर्जनमिमान्तनोत्वरिष्ठं जनगुंशमिमं दधातु विश्वे देवास इह मादयन्तामों प्रतिष्ठः। ओम हृदयाय नमः। ओम अबोध्यग्निः समिधा जनानां प्रतिधेनुमिवायति मुखासम्माजभ इव प्रयामुजिहानः प्रभानव शिशुतेनाकमच्छ शीर्षे स्वाहा। मूर्धानन्दिवो अरतिं पृथिवा वैश्वानरमृत आजातमग्निं मा कविगुं सम्राजमतिथिजनानामासन्नापात्रं जनयन् देवः। शिखा। शिखायै वषड मर्माणि ते वर्मणा साधयामि सोऽवस्त्वराजावृतेनानुवसां मा उरोर्वरेयो वरुणते क्रीडयन्तु जन्त्वानुदेवा मदन्तोः कवचाय हों ॐ विश्वतचक्षुरुतो विश्वतो मुखो विश्वतो बाहुरुत विश्वतिस्वात सम्बाहुभ्यासपतितेर्द्या वा भूमि जनयन् देव एकः नेत्रत्रय बौखट हरि ॐ मानस्तोके तनये मान आयुकिमानो गोकुमानो अस्वे कुरीरिकः मानो वीरानुद्रभावधीनो रे हविगमन्तः सदमित्वा हवामहे अस्त्राय फट। 3 बार ताली बजाओ, हाथ धो लो। श्रृंगी ले लेंगे क्या बांध ये रुद्राक्ष पे चलिए अभिषेक के चलते तक भगवान शंकर का आप लोग ध्यान लगाते रहेंगे पीछे दे देंगे और भगवान शंभू पे ध्यान केंद्रित रखते हुए रुद्राभिषेक जो है ना डालेंगे सर्वप्रथम। अच्छा उसको थोड़ा ढीला रखिएगा है ना, ताकि सभी को समझ भी जाए और उधर समस्याएं ना हो। कौन आप बैठे, कौन बैठे? आप बैठे। चलिए प्रारंभ करेंगे। बोले शंकर भगवान की जय। इधर इधर ऐसे ऐसे होना। हाँ हरि ओम। गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वशो मम आहमजानि गर्भध्वमा त्वमजासि गर्भधम्म गायत्री त्रिष्टुप् जगत्यनुष्टुपङ्क्त्या सह बृहत्तुष्णिः ककुप्सूचिभिः संयन्तु त्वा द्विपदा चतुष्पदा त्रिपदा षट्पदः विछन्दाश्च छन्दाः सूचिभिः संयन्तु त्वा सहस्तोमाः आवृतः सह प्रमारिखयः सप्तदेव्याः पूर्वेखां पन्थामनुदस्य धीरा अन्वालेभिरे रथ्यो नरस्मिन् जज्जाग्रतो दूरमुदैति दैवं तदुसुप्त्यस्य तथैवैति दूरङ्गमं ज्योतिकां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु जेन कर्मण्यपशो जग्ने कृण्वन्ति विदथे कुधीरा पूर्वं जक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु जज्ञानमुत चेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासु जस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु जेनेतं भूतं भुवनं भवित प्रकृतेन मृतेन सर्वं मा जेन जग्नस्तायते सप्तहोतान् तन्मे मनः शिवसङ्कल्पमस्तु जस्मिन् ऋचः सामजजोगुं जस्मिन् प्रतिष्ठिता रथनाभा विवारा जस्मृषितगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथीरसस्वानिवजन मुख्याने नीयते सुभिर्वाजिन इव हृत्प्रतिष्ठां जतजिरञ्जविष्टन् मनः शिवसङ्कल्पमस्तु हरिः ॐ मा सहस्रशीरिखा पुरुषः सहस्राक्षः सहस्रपाता स भूमिगुं सर्वसपृथवा पुरुष एवेदगुं। काव्यं मा उतामृतत्वशेषानो यदन्नेनातिरोहति एतावानुष्वमहिमातो जायाश्च पूरुखः पादोऽस्य विश्वा भूतानि त्रिपादस्यान्मृतं दिवि त्रिपाद ऊर्ध उदैत्पुरुखः पादो स्नेहा भवत् पुनः ततो विकवं विक्रामशासनानशने अभिततो विराड जायत विराज अधिपूरुखः स जातो अन्त्यरिषतपस्यात् भूमिर्मतो पुरः तस्मात् ज्ञा सर्वौ संवृतं मृगदा जम्मा पशुस्ताञ्चक्रे वायव्यानारण्य शोभयादतः गावो हजग्निरे तस्मात् तस्मात् जाता अज पुरुखं व्यदधुः कथिताभ्यकल्पयन्न मुखं किमस्यासीत् किं बाहु किमोरोपादौ चेते ब्राह्मणोऽस्य राजन्यः कृतः ऊरु तदस्य यद्वैश्यः पृथिव्याङ्गुं शूद्रो अजायत चन्द्रमा मनसो जातृशोः सूर्यो श्रोत्राद्वा यश प्राणस्य मुखादग्निरजायत नाभ्य आशेदन्तरिक्षगुं शिष्णोर्द्यौः समवर्तत पृथिव्याम्भो श्रोत्रात् तथा लोकान् अकल्पयन्न यत्पुरुषेण विखादेवा युग्नमतन्वद वसन्तोऽस्यासीदाज्यं ग्रीकमहासर्ध्यभिः परिधयस्त्रिः सप्तसमितः कृताः देवा यज्ञन्तन्वाना अभन्दन् पुरुखं पशुं मा जग्नेन जग्नमयजन्त देवा माणिप्रथमान्यासन्ना ते हनाकं महिमानः सचन्त्र यत्र पूर्वे साध्याः सन्ति देवः अद्भ्यः संवृतः पृथिव्यैरसाश्च विश्वकर्मणः समवर्तत्याग्रे तस्य तष्टाभिततद्रूपमेति तन्मर्तस्य देवत्वमाजानवग्रे वेदाहमेतं पुरुषं महान्त्यमादित्यवर्णं तमसः परस्तात् तमेव विदित्वाति मृत्यु विततेयनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरा तस्मिन् हस्तस्थुर्भुवनानि विश्वा देभ्यो आदपति यो देवानां पुरोहितः पूर्वो यो देवि जातो नमो रुजं ब्राह्मये रुजं ब्राह्मण जनयन्तो देवा अग्रे तद्भ्रुवन्ना स्वैवं ब्राह्मणो विद्यातस्य देवा असनवसे श्रीश्च ते लक्ष्मीश्च पत्न्यापहोरात्रे पार्श्वे नक्षत्राणि रूपमस्मिन मा ईषणनिखाणं मुम्म इखाण सर्वलोकं महिखाणः हरिः ॐ मा आसुः श्रीसा भृगभो न भीमो घना घनः शोभणशरिखणीनां मा सङ्क्रन्दनो निमिक एकवीरः शतगुंसेना अजयसाकमिन्द्रः सङ्क्रन्दनेन निमिखेन जिष्णुना जुत्कारे जिष्णुना तदिन्द्रेण जयत सहध्वं जुदो नर इकुहसेन सृष्णा स इकुहस्तैः स निखिङ्गभिर्वसि सगुं सयुधो इन्द्रो गणेन सगुं सोमपाबाहु शिर्युग्धन्वा प्रतिहिताभिरस्ता बृहस्पतिः परिधीया रथेन रक्षोहा मित्रा अपवादमानः प्रभञ्जन्सेना प्रमिणो जुधा जयन्नमेद्यविदारथानां मा बलविज्ञाय सवीरः प्रवीरः सहस्वान्वाजी सहमान उग्रः अभिवीरो अभिसद्वासहो जादेवेन्द्र तिष्ठमागोतवित गोत्रभिदङ्गो विद्वं बाहुञ्जयन्तमर्मिणम् ओजसा इमगुं सजाता अनुवीर्यतन्द्वमिन्द्रगुं सुखाय अनुषगुं रभतध्वम् अभिगोत्राणि सहसा गाहमानो दयो वीरः सतमेन्द्रो इन्द्रः माकगुंसेना अवतुत्प्रयसो इन्द्र आसान्नेता बृहस्पति दक्षिणा जग्नपुर एतु सोमा देवसेनानाभजन्तीनां जयन्तीनां मरुतो जन्त न इन्द्रस्य विष्णो वरुणस्य राज्ञा आदित्यानां मरुता गुंसर्द उरम्मा महामानसा भुवन चवानां गोखो देवाना जयता मुदसात उदरिकवयगवन् सुत्वानां सुनामानामनागुंसि उदित्रहन् वाजिनां जन्तृभोखाः अस्माकमिन्द्रे समिधे खुद्वे इखवा जयता अयन्तु अस्माकवीरे उत्तरे भवन्तस्मा उदेवा विखाः वेको अभिकाञ्चित्रं प्रबलो भयन्ति गृहाणाङ्गान्यप्य परेहि अभिप्रेहि निर्दहिर्षु शोकैरन्धै मित्रं तमसा सचन्ताम् अवशिष्टा परापदा सर्वे ब्रह्मशगुंसिते गच्छान् प्रपद्यमां काञ्चनोचिकः प्रेता जयता नरः इन्द्रो वः सर्मजचतो उग्राः सन्दो बाहवो नादृश्या यथा सदा असौ जेसेना मरुता परेखाभेति न ओजसा प्रदमाना ताङ्गुहत तमसा प्रभृतेन जथामि अन्यो अन्यन्यजानना चित्रबाणः सम्पतन्ति कुमार विशिका इव तन्नो इन्द्रो बृहस्पतिर्शर्मजतुः विश्वाः शर्मजतुतो मर्माणि ते वर्मणा साधयामि सोमस्वराजा। पुरर्वरीयो वरुणते कृणोतु जन्तन्त्वानुदेवा मदन्तो हरिः ॐ मा बिभ्राट् बृहत् पिबतु सौम्यं मद्वायुर्ददग्नपतव विहृतं मा वादजूतो जो अभिरक्षति मना प्रजाः पुपोख पुरुधा विराजति उदित्यञ्जात वेदसन्देवं वहन्ति केतवादृशे विश्वाय सूर्यं मा येना पावकचक्षसा भुरण्यन्तं जनान् अनूतं वरुण पश्यसि देव्या पत्र आगातगुं सूर्यात् त्वचा मध्वपुंसमञ्जाते तं प्रत्नतायं विसृन्देवानां मातं प्रत्नता पूर्वता विश्वते मता ज्येष्ठता तिम्बरहि कदगुं सर्विदं मा प्रतिचीनं वृजनन्दो हसे धुनीमायं सुवर्षसे अयं वेन सूर्यप्रश्निगर्भा ज्योतिर्जरायुर्जसोऽभिमाने इमपागुं सङ्गमे सूर्यससि सुन्नविभ्रमतिभिरिहन्ति चित्रं देवानामुदकादनं चक्षुर्मित्रस्य वरुणस्ने आप्याद्या वा पृथिवी अन्तरिक्षगुं सूर्य आत्मा जगतसुखश आन इडाभिर्वसे सुसते विश्वानरः सविता देव एतो अपि जथानो जुवानो मस्तानो विश्वं जगतः विक्वे मनिका जते जगद्वृदहन् सूर्यः सर्वन्तदिन्दते वशे तरणे विश्वदर्शो कृतसि सूर्यः विश्ववाभासि रोचनं मा तसूर्यस्देवत्यं महित्यामृतार्कृततो गुं सञ्जभारा यज्ञयुग्धहरितः सतस्ता दात्रातिता सनुस्ते तन्न मित्रस्य वरुणाभि विचक्षे सूर्यो रूपं कृणुदे रूपसे अनन्यमन्यद्रुपदस्य पाजा कृष्णमन्यधरिता शम्बरन्ति बणमहाम् असि सूर्यादित्य बणमहाम् असि महस्तो सतो महिमान् देव माम्। सूर्यः पिरोहितो व्युभुज्योतिर्दाम्य सायन्त इव सूर्यः विश्वेन्द्रभक्षता वसूनि जाने जजमान ओजसा प्रतिभागनधेधितं मा उद्यादेव उदिता सूर्यस्य निरगुंहसः प्रवृता निवृतात् तन्नो मित्रो वरुणो मामहन्ते सिन्ध्यो पृथिवीद्योः आकृष्णेन जजसा वर्तमानो निवेशयन्न मृतं मृत्यं च हिरण्ययेन सवितारतेन देवो जातिभुवनानि पश्यन्न भू ॐ भुव ॐ स्वाहा ॐ नमस्ते रुद्रमन्यव उतोत इकवे नमः उभ्यां मुतते नमः जाते रुद्रशिवा तनूरघोरा पापकासिनी त्वया सन्तमया गिरिचन्ताभिचाकसि जामिकुङ्गिरिसन्तहस्ते बिभृगस्तवे शिवां गिरिततां कुरु माहि गुंषीः पुरुखं जगता शिवेन वचसा गिरिसाच्छा वदामसि यथा नाश्रमितगुंशुमना असता अध्यवोचादतिवक्ता प्रथमो दिव्योऽभिकका अहिंस सर्वान् सदान्योधराचि परासुवाः असौ जस्ताम्रो अरुणा उत्तरप्रभुः सुमङ्गला जय चैन गुंरुद्रा अभिदुक्षोषित्रा सहस्रसो वैखा इमहे असौ जोवसर्वति नीलगृभ्भो विलोहिता उतैनङ्गोपा अदृशान्नजिशान् मृष्टा मृत्यार्तिना नमस्तु नीलगृह्वाय सहस्राक्षाय मेढुखे अतो ये अस्य सत्त्वानो हन्तेभ्यो करन् नमः प्रमुञ्च मुन्यर्भुरोर्जार्त्योर्जाम्मा जास्ते हस्तवा इखावा परभो भगवः विचन्दनुः कपर्दिनो विशल्यो बाणवा उत अनिशन्यसजानिकङ्गदिः जातेर्हेडे मेढुमहस्ते बभूवते धनुः तस्मान् विक्ष्मया परिभुजः परिते धन्वोर्हेतिस्मृतान् विश्रुते अथोजसा ईकृतानि देहितं मा अवतत धनुषगुं सहसते सदेशु शल्यमान सुमना भवः नमस्त आयुधाय नातताय धृष्णवे उभाभ्यां मुतते नमो बाहुभ्यां तव धनवने मानो महन्तमुत मानो अर्भकं मान उक्षन्तमुत मानोक्षितं मानोवधेः पितरं मोत्र मानस्पिरस्वान् वरुद्रिरिकः मानस्तोके तनये मान आयुखि मानो गोखुमानो अश्वे खुरीरिखः मानव्येरानुद्रभावधि नोरे हविकमन्तः श्वदमित्वा हवामहे हरिः ॐ मा स्वस्ति न इन्द्रो विस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारिक्षो वरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु पयः पृथिव्यां पय ओखधीखो पयोद्भ्यन्तरिक्षे पयोधाः पयस्वतिः प्रदिशः सन्तु मह्यं मा विष्णोरराटमसिर्विष्णो स्वप्नेस्थोर्विष्णोस्यूरसिर्विष्णोर्ध्रुवोऽसि वैष्णवति विष्णुत्वा अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता पशवो देवता रुद्रा देवता दित्या देवता मरुतो देवता विश्वे देवतेन्द्र देवता बृहस्पतिर्वरुणेन्द्र देवता। ओम सद्यो जातां प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवे भवस्वामां भवद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः। श्रेष्ठाय नमः। रुद्राय नमः। कालाय नमः। कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथाय नमः। नमनाय मनोन्मनाय नमः। अघोरेभ्यो घोरेभ्यः घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तुर्द्रूपेभ्यः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशान सर्वविद्यानाम् ईश्वर सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपति ब्रह्मा सिद्धो शिवो मे अस्तु सदा शिवो मा शिवो नाम शिवपते नमः पिता नमस्ते अस्तु मामा हिगुंषेः निवर्त्यां युद्धिनास्प्रजाय सुपोखाय सुप्रजाय सुवीर्जाय विश्वानि देव सवितुर्दुरितानि परासुव यद्भद्रं तन्न आसुवाद्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिर्स्वे देवाः शान्तिर्ब्रह्म। शान्ति सर्वगुं शान्ति शान्तिरेव शान्ति श्यामा शान्तिरेधि। ॐ सर्वे वाम् एकवेदानां गुणरसो यत्सां सर्वैकां मैवेन वेदानां गुणरसो नाभिसञ्चते। श्री ॐ शान्ति शान्तिः सुशान्तिर्भवतु सर्वरिष्टरिष्टुशान्तिर्भवतु। यदक्षरं परभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वरः। श्रीशाम सदा शिवेभ्यो नमो नमः। बोले शंकर भगवान की जय। धार जो बह रहा बाबूजी उसको बंद करेंगे उंगली से। चलिए कहेंगे साथ में अनेन कृतेन छोड़ते जाएंगे अर्चनेन पलटी कर कैसे छोड़ते जाएंगे। अनेन कृतेन महामृत्युंजय महारुद्र देवता प्रियंताम न मम तन्तु कामः। बोलो मावती महादेव की जय। फिर पुनः भगवान को शुद्ध जल से स्नान करवाइए। श्रृंगी रख देंगे बगल। तो छोड़ दीजिए आप, श्रृंगी रख दीजिए वहीं बगल। से लपेट दीजिए। हाँ रख दीजिए। जल से स्नान करवाइए पुनः भगवान का। शुद्धवालः सर्वशुद्धवालो मणिवालस्ते आश्विनः श्वेताः श्वेताक्षोरुणर्चे रुद्राय पशुपतये कारणायामा अपलिता रौद्रा नभो रूपा पार्जन्याः। नंदीश्वराय श्याम सदा शिवेभ्यो नमो नमः। शुद्धोदकेन जले स्नानान् समर्पयामि। मौली धागा जने में निकाल देंगे। पुष्प नीचे ध्यान चलिए भगवान वस्त्र जले में अर्पित करेंगे। ॐ युवा शुभाषा ब्रवीतगातु श्रियान् भवति सायमानः तं धीरासकवया उन्यन्ति स्वध्वमनसायां देव्ययन्तः भगवते शां सदाशिवेभ्यो नमो नमः। नन्देश्वराय महादेवेभ्यो नमो नमः। वस्तोद उपस्त्रेण समर्पयामि। स्नान्ते आचमनिकेन जलं समर्पयामि। जल से आचमन समर्पित करेंगे और आचमन छोड़ के एक पश्चात जो है जनेऊ समर्पित करेंगे भगवान पे। ॐ यज्ञोपवीतं परमं पवित्रं प्रजापतिर्य सहजं पुरस्तादायुष्यमुग्रं प्रतिमोहं च शुभ्रं यज्ञोपवीतं बलमस्तु तेज भगवते शाम्ब सदा शिवेभ्यो नमो नमः। यज्ञोपवीतं समर्पयामि। जले आचमन्यं समर्पयामि। जले आचमनीयान्ते हे कुंडादि तिलक समर्पित करेंगे भगवान पे। ॐ प्रपद्य भस्मनायो मनुष्य पृथिव्यैमग्नेः शगुं सृजात मातृभृष्ट्वा योजिस्मायात पुनः सदः भगवते शां सदाशिवभ्यो नमो नमः। त्रिपुण्डादितिलकं धारणं समर्पयामि। त्वां गन्धर्वाखानमुस्तमामिन्द्र स्वां बृहस्पतिः त्वामोखधे सोमो राजा विद्वान् यक्ष्माद्यमुच्यत भगवते शां सदाशिवेभ्यो नमो नमः। ॐ क्षन्नमीमदन्ताभ्यवप्रियाय धूखत नो नविष्ठया मते योजान विन्दते हरिः भगवते शां सदाशिवेभ्यो नमो नमः। भस्मानुलेपनं समर्पयामि। अक्षतं समर्पयामि। पुष्पमाल्यान् समर्पयामि। ओखदेः प्रतिमोद्ध्वं भुग्भवतेः प्रसूवरिः अस्वाजिष्णवः भगवते शां सदाशिवेभ्यो नमो नमः। पुष्पं समर्पयामि। पुष्पमाल्यां समर्पयामि। माल्यादीनि सुगन्धीनि माल्यात्यादीनि वै प्रभो मया हृतानि पुष्पाणि पूजार्थां प्रति गृहीतां नरनेश्वराय शां सदाशिवेभ्यो नमो नमः। पुष्पमाल्यां समर्पयामि। तत्रादौ बिलपत्राणि समर्पणं मा नमो बिल्बिने च कवचिने च नमो वर्मिणे च वरुथिने च नमः श्रुताय च सुदसेनाय च नमो दुन्दुभ्याय च हनन्याय च त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रिआयुधं त्रिहजनं पापसंहारं बिलपत्रांश्यमार्पणां श्रीशां सदाशिवेभ्यो नमो नमः। बिलपत्राणि समर्पयामि। बिलपत्रान्तेः दुर्वाकुरानान् काण्डात् काण्डात् प्रोहन्ति परुखा परुखस्परि एवानो दुर्वे पतनुषेणस्तेन च दुर्वाकुरानान् समर्पयामि। बिलपत्राणि समर्पयामि। पुष्प समर्पयामि। पुष्पमाल्यां समर्पयामि। नानापरिमद्व्यैकरणम् अहिरिव भोगैः प्रजेतिं बाहुञ्जायां हेतिं परिबाधमानः सग्नो विद्वद्वायुधानि विद्वान् पुमा पुमागुंसं परिपाततु विश्वतः सर्वोपचारार्थे गन्धक्षतं समर्पयामि। चलो घुमा दो। ॐ चन्द्रमा मनसो जातृचुषोः सूर्यो वजायत श्रोत्राद्वायुष्य प्राणस्य मुखादग्निरजायत इदगुं हविः प्रजननं मे अस्तु दशवि सर्वगणगुं श्रुतये आत्मा शनि प्रजा शनि पशुशन्यलोकभनि वयशनिः अग्निः गणां बहुला मे पवित्रमं जल से आचमन करेंगे, थोड़ा जल लेकर के हस्त प्रक्षालन करेंगे और भगवान पे नैवेद्य समर्पित करेंगे। आनंदरी सौंदर्य रत्नांगरी निर्धूताखिल पावन करी प्रत्यक्ष माहेश्वरी प्रालयांचर वंश पावन करी काशीपुराधीश्वरी भिक्षांदे कृपावलंबन करी मातान्पूर्णेश्वरी अन्नपूर्णे सदापूर्णे शंकर प्राणवल्लभे ज्ञान वैराग्य सिद्ध्यर्थं भिक्षांदेहि च पार्वतीं माता च पार्वतीं देवीं पिता देवो महेश्वरा बान्धवा शिवभक्तश्च स्वदेशो भुवनत्रयं नैवेद्यं निवेदयामि नैवेद्यान्तेर्आचमनिकेन जलं समर्पयामि। जल से आचमन सामने रखो, सामने सामने रखो। ओम ग्रास मुद्रा प्रदर्शेदम प्राणाय स्वानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा मध्ये मध्ये जलाचमन्यं जलं समर्पयामि। जल से आचमन समर्पित करेंगे। जलाचमन्यं जलं समर्पयामि। आचमनान्ते यथाशक्ति द्रव्य दक्षिणायाम द्रव्य को समर्पित कर दीजिए भगवान पे। हिरण्यगर्भः समर्थत्याग्रे भूतस्य जातः पत्रेक आशीतस्य तधार पृथिवीं मात्यामुते मा तस्मै देवाय हविखाय विधिं मा भगवेशां सदाशिवेभ्यो नमो नमः। द्रव्यं समर्पयामि। द्रव्यान्ते ताम्बूलं माजत्पुरुषेण हविखा देवाय मतन्वत वसन्तो शासि दाज्यं गृह्मैदमः शरध्यविः ताम्बूलं समर्पयामि। द्रव्यं समर्पयामि। चलिए चावल रख लेंगे और बेलपत्ता हो तो बेलपत्ता रख करके हाथ जोड़ करके भगवान से क्षमा याचना प्रार्थना करेंगे। वंदे देव उमापतिं सुरगुरुं वंदे जगत्कारणं वंदे पन्नगभूषणं मृगधरं वंदे पशूनां पतिं वंदे सूर्यसुसाङ्गवह्निनयनं वंदे मुकुन्दप्रियां वंदे भक्ताञ्जनं श्रेयं च वरदं वंदे शिवां शङ्कर। ध्यायेत नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवराभीतिहस्तं प्रसन्नं पद्मासीनं समन्तात् स्तुतिमगणैर्व्याघ्रकृत्यं वसानां विश्वाद्यं विश्ववन्यं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं भगवते शां सदाशिवेभ्यो मृत्युञ्जय देवेभ्यो नर्मदेश्वराय महादेवेभ्यो नमो नमः। क्षमा प्रार्थनां नमस्कृत्यान् समर्पयामि। महामृत्युंजय भगवान की जय, महादेव की जय। हस्ते जलमादाय जल लेंगे, सीधे हाथ जल लेंगे, बोलेंगे अनेन कृतेन पूजनेन नर्मदेश्वर साम सदा शिव पूजन प्रियंताम नमः। सामने छोड़ दें। यजमानस्य कामः अपन आसन में जल छा डाल के खड़े हो जाए। खड़े हो जाओ आरती में, आरती है ना, खड़े हो जाएंगे आप लोग, आरती करेंगे भगवान। जल घुमा लो। ॐ जय शिव ओंकारा मन भज शिव ओंकारा ब्रह्मा विष्णु सदाशिव बोले भोलेनाथ महाशिव हरदांगे धारा। ॐ हर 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 महादेव एकानन चतुरानन पंचानन राजे भोले पंचानन राजे हंसासन गरुडासन हंसासन गरुडासन वृषवाहन साजे। ॐ हर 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 महादेव दो भुज चार चतुर्भुज दस भुज अति सोहे भोले दस भुज अति सोहे तीनों रूप रखता शिवाजी को रूप रखता त्रिभुवन जन मोहे। ॐ हर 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 महादेव अक्षमाला वनमाला मुंडमाला धारे भोले मुंडमाला धारे चंदन मृद मद चंदा केसर मृद मद चंदा भोले शोभकारी। ॐ हर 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 महादेव श्वेतांबर पीतांबर वाघांबर अंगे भोले वाघांबर अंगे सनकादिक गरुडादिक सनकादिक भूतादिक संगे। ॐ हर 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 महादेव कर के मध्य कमंडल चक्र त्रिशूल धरता मम डमरु त्रिशूल धरता करता जग हरता सुख करता दुख हरता जग पालन करता। ॐ हर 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 महादेव ब्रह्मा विष्णु सदाशिव जानत विवेका भोले जानत विवेका प्रणवाक्षर के मध्य ओमाक्षर के मध्य आते एका। ॐ हर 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 महादेव काशी में विश्वनाथ विराजे नंदे ब्रह्मचारी भोले नंदे ब्रह्मचारी निता उत दर्शन पावत रुचि रुचि भोग लगावत महिमा नारी। ॐ हर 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 महादेव त्रिगुण स्वामी जी की आरती जो कोई नर गावे भोले प्रेम साहित्य जावे गात शिवानंद स्वामी मन भजत महामुनि ज्ञानी मन वांछित फल पावे। ॐ हर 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 महादेव ॐ जय शिव ओंकारा मन रट। शिव ओमकारा, शिव पार्वती का प्याला, शिव जटा में गंगा धारा। मस्तक त्रिपुंड विराजत, मस्तक त्रिपुंड विराजत, ओळत मृगशाला। ओम हर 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 महादेव, ओम हर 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 महादेव, ओम हर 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 महादेव। कपूर जला लेंगे। कर्पूरगारा करुणावतारा संसार सारा भुजगेन्द्रहारा सदा वसन्तं हृदयारवृन्दे भावं भवानी सहितं नमामि। मंदारमाला कुलकालकाये कपालमाला कितशेखराय दिगंबराय च दिव्यंबराय नमः शिवाय च नमः शिवाय नमः शिवाय च नमः शिवाय। अर्ध परिक्रमा करना है, आधा परिक्रमा। जे तीर्थानि प्रचरन्ति स्थानि खङ्गिणः ते सहस्रयोर्जने वदन् वा नितन्मसे यानि कानि च पापानि जन्मान्तरकृतानि च तानि सर्वाणि पश्यन्तो प्रदीक्षणायां प्रदे प्रदे। जलिनसैतलैकरणं पुष्पै देवादिवन्दनम् आरोग्यार्थे आत्मादिवन्दनं हस्तो प्रक्षाल्यं कुर्यातः। हस्ते अक्षत पुष्पं गृहीत्वा हाथ पर पुष्प ले लेंगे, बिल्व पत्र ले लेंगे, श्वेत अक्षत लीजिए, भगवान से पुष्पांजलि एवं प्रार्थना कीजिएगा। हरि ओम। यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्य सन्नत्ते हनाकं महिमानः सचन्त यत्र पूर्वे साध्या शान्तिदेवः। हरि ओम। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात्। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्। हरि ओम। कात्यायनी च विद्महे कन्याकुमारी च धीमहि तन्नो देवी प्रचोदयात्। हरि ओम। महालक्ष्मी च विद्महे विष्णु पत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। श्रीमन्दिकामगुलजम्बडपागलब्जे पुण्यागजाधिकरमेश्वरजालपुष्पै बिलवप्रभातुलसीदलमञ्जले मे त्वं पूजयामि जगदीश्वर मे प्रसीद। गोविंद मेरे यह प्रार्थना है, भूलो न मैं नाम कभी तुम्हारा, निष्काम होकर दिन रात गाऊं गोविंद दामोदर माधवेति। नाना सुगंध पुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिर्मया दत्त्वा गृहाणां परमेश्वर। श्री सांब सदा शिवाय नमो नमः। श्री मृत्युंजय देवताभ्यो नमो नमः। प्रार्थना पूर्वकं नमस्कारं समरे पयामि। भगवान के चरणों पर समर्पित कर दे। आइए सभी भक्त मिलकर जयकारा लगाएंगे। बोल वृंदावन बिहारी लाल के जय, जगन्नाथ स्वामी के जय, राजवलोचन सरकार के जय, सियावल रामचंद्र महाराज के जय, और हनुमंत लला के जय, ग्राम के देवी देवताओं के जय, इष्ट देवी देवताओं के जय, कुल देवी देवताओं के जय, भूतेश्वरनाथ महाराज के जय, नीलकंठ भगवान। भगवान के जय। बमलेश्वरी मैया के जय। शीतला महारानी के जय। बंजारी माता के जय। महामाया देवे के जय। धर्म के जय हो। अधर्म का नाश हो। प्राणियों में सद्भावना हो। विश्व का कल्याण हो। गौ हत्या बंद हो। गौ माते की सेवा हो। अपने अपने माता पिता की जय हो। गुरु गोविंद के जय हो। आज के जय हो। धर्म सम्राट श्री करपात्रे जी महाराज के जय हो। आद्य गुरु शंकराचार्य भगवान के जय हो। नीम करौली बाबा के जय हो। बागेश्वर धाम सरकार के जय हो। पूज्य गुरुदेव भगवान के जय हो। व्यास जी महाराज के जय हो। मृत्युंजय महाराज के जय हो। नमः पार्वती पतये हर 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 महादेव शंभो। आरती प्रसाद ले लेंगे। दादू हो गया।